वेलकम टू ईपीजी पाठशाला। ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपादसुब्रह्मण्यः हैदराबाद नगरे पोट्टि श्रीरामुलु तेलुगु विश्वविद्यालये संस्कृत आचार्यः अहमस्मि। अस्मिन् पाठे एते मुख्याः अंशाः वर्तन्ते। उत्तरार्धेन चापि नार्धः इदं प्रकृतम् उत्तरोत्तरानुवर्तिष्यते। अन्यार्थमपि प्रकृतम् अन्यार्धं भवति। शाल्यर्धं कुल्याः प्रणीयन्ते ताभ्यश्च पानीयं पीयते उपस्पृश्यते च। अथवा सापेक्षोऽयं श्नान्ता इति स्त्रीलिङ्गनिर्देशः। अर्धग्रहणञ्च समासकन्विध्यर्थम् अध्यर्थग्रहणञ्च समासकन्विध्यर्थम् अध्यर्थशूर्पम् अध्यर्थकम् लुकिचाग्रहणम् अध्यर्थपूर्वेति विहाय द्विगोर्लुकसंज्ञायाम् इत्येव सूत्र्यते। अर्धपूर्वपदश्च पूरणप्रत्ययान्तः समासकन्विध्यर्थम् अर्धपञ्चमशूर्पम् अर्धपञ्चमकम् अधिकग्रहणञ्चालुकि समासोत्तरपदवृद्ध्यर्थम् बहुव्रीहौ चाग्रहणम् बह्वादीनामग्रहणम् इति सूत्रप्रत्याख्यानम् इति एते विषयाः अस्मिन् पाठ्यांशे मुख्याः वर्तन्ते। इदानीम् अस्य पाठस्य उपोद्घातः संग्रहेण मया उच्यते। इतः प्राक् किमुक्तं? श्नान्ताषट् इति सूत्रे संख्यापदानुवृत्तये प्रयोजनम् उत्तरार्थं च इत्युक्तं किल? उत्तरार्थेन चापि नार्थः इति इदानीम् उच्यते। इदं प्रकृतम् उत्तरत्र अनुवर्तिष्यते इति। तत्र एवम् उक्तं किल? तत्र श्नान्ताषट् इत्यत्र संख्यापद अनुवृत्तये तत्र बहुगणवतुडति संख्या इति सूत्रे संख्यापदं कर्तव्यम् इत्युक्तं किल? तत्र एवमुच्यते उत्तरार्थेन चापि नार्थः इति। इदं प्रकृतम् उत्तरत्र अनुवर्तिष्यते इति। बहुगणवतुडति संख्या इति सूत्रे संख्यापदमस्ति, तदेव संख्यापदं तत्र अनुवर्तिष्यते। तत्र अयं प्रश्नः अस्ति, अयभोः तत् संज्ञावाचकम्। अत्र तु श्नान्ताषट् इति सूत्रे तु संज्ञिसमर्पकेण भाव्यं। कथमिति इत्युक्तौ अन्यार्थमपि प्रकृतम् अन्यार्थं भवति इति उपपादितं भाष्ये। शाल्यर्धं कुल्याः प्रणीयन्ते ताभ्यः उपस्पृश्यते पानीयञ्च पीयते इत्यादि। अतः तस्मिन् सूत्रे संख्यापदं संज्ञावाचकं भवतु, अत्र तु संज्ञिसमर्पकं भवितुमर्हति। अथवा सापेक्षोऽयं श्नान्ता इति स्त्रीलिङ्गनिर्देशः इति। अनुवृत्तिर्मास्तु श्नान्ताषट् इति केयं श्नान्ता इत्युक्तौ सापेक्षः संख्या इति तत्र आगच्छति। श्नान्ता संख्या षट्संज्ञा स्यादित्यर्थः लभ्यते। अध्यर्थग्रहणञ्च समासकन्विध्यर्थम् इति अनन्तरं वार्तिकं वर्तते। संख्यासंज्ञायाम् अध्यर्थग्रहणं कर्तव्यं, नाम अध्यर्थशब्दस्यापि संख्यासंज्ञा वक्तव्या इति। अध्यर्थशूर्पम् अध्यर्थकम् इति प्रयोजनद्वयम् उक्तम्। अध्यर्थेन शूर्पेण क्रीतम् इत्यर्थे अध्यर्थशूर्पम् इति तत्र समासः भवति। एवम् अध्यर्थेन क्रीतम् इत्यर्थे अध्यर्थकम् इति रूपमपि भवति।
लुकि च ग्रहणं यदि अध्यर्थशब्दस्य संख्यासंज्ञा विधीयते तर्हि अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् इति सूत्रे अध्यर्थपूर्वेति विहाय द्विगोर्लुगसंज्ञायाम् इत्यपि वक्तुं शक्यते। अनन्तरं वार्तिकम् अर्धपूर्वपदश्च पूरणप्रत्ययान्तः इति। यः शब्दः अर्धपूर्वपदः भवति पूरणप्रत्ययान्तः भवति तस्यापि संख्यासंज्ञा वक्तव्या। किमर्थं? समासकन्विध्यर्थम् इति। तत्र अर्धपञ्चमशब्दः वर्तते। अर्धपञ्चमशब्दे अर्थशब्दः पूर्वपदं वर्तते, पञ्चमशब्दः पूरणप्रत्ययान्तः शब्दः वर्तते। अतः अर्धपञ्चमशब्दस्य संख्यासंज्ञायां तेन साकम् अर्धपञ्चमशूर्पम् इति तदितार्धोत्तरपदसमाहारे च इति समासः सिद्ध्यति। एवम् अर्धपञ्चमेन क्रेतमित्यर्थे संख्याया अतिशदन्तायाः कन् इति कन् प्रत्ययोऽपि सिद्ध्यति। अधिकग्रहणं चालुकि समासोत्तरपदवृद्ध्यर्थम् इति अनन्तरं वार्तिकम्। अधिकग्रहणं च अर्थात् संख्यासंज्ञायाम् अधिकग्रहणं कर्तव्यं, नाम अधिकशब्दस्यापि संख्यासंज्ञा वक्तव्या। अलुकि लुक् भिन्नविषये किं प्रयोजनं? समासोत्तरपदवृद्ध्यर्थं। समासः प्रयोजनम्, उत्तरपदवृद्धिश्च प्रयोजनम्। बहुव्रीहौ च ग्रहणं संख्यया व्ययासन्नादूराधिकसंख्याः संख्येये इत्यस्मिन् सूत्रे संख्यापदेनैव अधिकशब्दस्यापि ग्रहणे सिद्धे अधिकपदं नावश्यकम् इत्युच्यते। अन्ततः बह्वादीनाम् अग्रहणम् इति सूत्रं प्रत्याख्यातम्। उत्तरार्धेन चापि नार्थः संख्याग्रहणेन इति वार्तिकम्। उत्तरार्थमपि बहुगणवतुडति संख्या इति सूत्रे संख्याग्रहणं नैव कर्तव्यम् इति। इतः प्राक् किमुक्तं? श्नान्ताषटु इति सूत्रे संख्यापदानुवृत्तये बहुगणवतुडति संख्या इति सूत्रे संख्याग्रहणं कर्तव्यमित्युक्तं। तत् आवश्यकं नास्ति। कुतः? इदं प्रकृतम् उत्तरत्रानुवर्तिष्यते इति। बहुगणवतुडति संख्या इति सूत्रे यत् संख्यापदमस्ति तदेव श्नान्ताषट् इत्यत्रापि अनुवर्तिष्यते। एवञ्च शान्ता नान्ता च संख्या षट्संज्ञा स्यात् इत्यर्थः लब्धः किल। पामानः विप्रुषः इत्यत्र पामन शब्दस्य विप्रुष शब्दस्य च संख्यासंज्ञा वारिता किल। सत्यम्। एतदुपरि एकः प्रश्नः अस्ति। अयि भोः, इदं वै संज्ञार्थम् उत्तरत्र च संज्ञिविशेषणेन अर्थः इति। अयि भोः, बहुगणवतुडति संख्या इति सूत्रे यत् संख्यापदम् अस्ति तत् संज्ञार्थं भवति। अत्र तु श्नान्ताषट् इत्यत्र तु संज्ञिविशेषणेन अर्थः। यदि संख्यापदम् अनुवर्तते तर्हि संज्ञिनः श्नान्तस्य विशेषणं भवति। न चान्यार्थं प्रकृतम् अन्यार्थं भवति। अन्यार्थं प्रकृतं यत् अन्यार्थं कथं वा भवितुमर्हति? संज्ञावाचकत्वेन स्थितं तत्पदं संज्ञिसमर्पकत्वेन कथं प्रकृतं भवति? न खल्वपि अन्यत् प्रकृतम् अनुवर्तनात् अन्यत् भवति। तत् संज्ञासमर्पकत्वेन स्थितं पदम् अनुवर्तनात् संज्ञिसमर्पकत्वेन कथं भवेत्? न हि गोधा सर्पन्ति सर्पणात् अहिर्भवति इति लौकिकदृष्टान्तोऽपि अस्मिन् विषये भाष्ये प्रदर्शितः। एषा शङ्का कृता किल, न चान्यार्थं प्रकृतम् अन्यार्थं भवति इति। भोः, अन्यार्थमपि प्रकृतम् अन्यार्थं भवति। लौकिकदृष्टान्तः अस्ति। शाल्यर्धं कुल्याः प्रणीयन्ते। ताः कुल्याः केवलं शाल्यर्धमेव वा? नास्ति। ताभ्यश्च
पानीयं पीयते, उपस्पृश्यते च, शालयश्च भाव्यन्ते। एवञ्च शाल्यर्थं याः कुल्याः प्रणीताः ताभिः कुल्याभिः अन्यत् प्रयोजनं वर्तते वा न वा? अन्यार्थं कृतं अन्यार्थं वर्तते वा न वा? एवमेव सौम्यार्थं कृतं तत्पदं सौम्यसमर्पकमपि भवितुमर्हति। अपि च इदमपि उक्तं भाष्ये न खल्वपि अन्यत् प्रकृतम् अनुवर्तनात् अन्यद् भवति। केवलम् अनुवृत्तिमात्रेण अन्यद् भवति वा? न हि गोधा सर्पन्ति सर्पणात् अहिर्भवति इत्युक्तं किल। इदं समाधानं भोः भवेत् द्रव्येषु एतदेवं स्यात्, गोधादि विषये द्रव्य विषये एवं स्यात्। शब्दस्तु खलु येन येन विशेषेण अभिसंबध्यते तस्य तस्य विशेषको भवत्येव। अत्र व्याख्याने एवमुक्तं प्रदीपे स्वरितत्वेन वाक्यांतरे शब्दान्तरं वाक्यार्थानुग्राहि वस्तु प्रतिपादन योग्यम अनुमीयते सादृश्यात्तु तत्वाध्यवसायः इति। एवञ्च शब्दस्तु खलु येन येन विशेषेण अभिसंबध्यते तस्य तस्य विशेषको भवति इत्युक्तम्। अतः द्रव्य विषये तथाविध नियम सद्भावेपि शब्द विषये तथाविध नियमस्य अभावात् बहुगणवतुडति संख्या इति सूत्रे संख्यापदं संज्ञा समर्पकं भवेन्नाम श्नान्ताषट् इत्यत्र संख्यापदस्य तस्यैव संख्यापदस्य अनुवृत्त्यनन्तरं तच्च पदं संज्ञि समर्पकमपि भवितुमर्हति। सापेक्षोऽयं निर्देशः। उत्तरत्र श्नान्ताषट् इत्यत्र अनुवृत्त्यर्थं बहुगणवतुडति संख्या इति सूत्रे संख्याग्रहणं कर्तव्यम् इत्युक्तं किल। तत्र इदं समाधानम् उक्तं प्रकृतम् अनुवर्तिष्यते इत्युक्तम्। अर्थात् बहुगणवतुडति संख्या इति सूत्रे यत् संख्यापदमस्ति तदेव उत्तरत्र अनुवर्तिष्यते इत्युक्तम्। तत्र काचन अरुचिः प्रदर्शिता। अयि भोः तत्र श्नान्ताषट् इत्यत्र यत् संख्यापदम् अनुवर्तते तत् संज्ञसमर्पकं। वस्तुतः बहुगणवतुडति संख्या इति सूत्रे यत् संख्यापदं तत् संज्ञासमर्पकम्। अनुवर्तमानं संज्ञासमर्पकं यत् संख्यापदं कथं संज्ञसमर्पकं स्यात् इति। अतः अनया अरुच्या अन्यसमाधानमुच्यते अथवा सापेक्षोऽयं निर्देशः इति। श्नान्ताषट् इत्यत्र श्नान्ता इति सापेक्षोऽयं स्त्रीलिङ्गनिर्देशः। शान्ता नान्ता च का षट्संज्ञका भवति। शान्ता नान्ता च कीदृशी षट्संज्ञां भजते इति अपेक्षा वर्तते। न चान्यत् किञ्चित् अपेक्ष्यमस्ति संख्यां विना, तेन संख्यामेव अपेक्षिष्यामहे। अतः संख्या इत्यस्यैव तत्र अनुषङ्गः भवति। शान्ता नान्ता च संख्या षट्संज्ञा स्यात् इत्यर्थः लभ्यते। तत्र अनुवृत्त्यर्थं संख्यासंज्ञासूत्रे संख्यापदं नैव कर्तव्यम् इति लब्धम्। तत्र व्याख्याने इदमुक्तं तत्र प्रकृतत्वात् अन्यपदार्थत्वेन संख्या स्वरितत्वेन विनापि अपेक्ष्यते इत्यर्थः इति।
इदमप्युक्तं तथा च लौकिकः अपेक्षालक्षणः अधिकारः इति भावः इति च अध्यर्थग्रहणञ्च समासकन्विध्यर्थम् इति वार्तिकम् संख्यासंज्ञासूत्रे अध्यर्थग्रहणं कर्तव्यं किं प्रयोजनं समासविधिः प्रयोजनं कन्विधिः प्रयोजनं समासविधिः प्रयोजनमित्यस्य इदम् उदाहरणम् अध्यर्थशूर्पम् इति अध्यर्थेन शूर्पेण क्रीतम् इत्यर्थे तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासः कर्तव्यः तद्धितार्थे विषये उत्तरपदे च परे समाहारे च वाच्ये दिक्संख्ये प्राग्वतो समस्येते इत्यर्थः तत्र अध्यर्थशब्दस्य यदि संख्यासंज्ञा स्यात् तदानीमेव अध्यर्थेन शूर्पेण क्रियतमित्यर्थे अनेन सूत्रेण समासः सिद्ध्यति नो चेत् नैव सिद्ध्यति अतः अवश्यम् अध्यर्थशब्दस्य संख्यासंज्ञा वक्तव्या प्रक्रिया मया उच्यते अध्यर्थेन शूर्पेण क्रियतम् इत्यर्थे तद्धितार्थे विषये संख्यावाचकेन अध्यर्थशब्देन तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासे समासत्वात् प्रातिपदिकसंज्ञायां सुब्लुकि अध्यर्थशूर्पा इति जाते शूर्पादयन्यतरस्याम् इति सूत्रेण विकल्पेन ऐ प्रत्यये तदभावे ठञ् प्रत्यये वा कृते अध्यर्थपूर्व द्विगोर्लुगसंज्ञायाम् इति सूत्रेण तयोः लुकि अध्यर्थशूर्पम् इति रूपं भवति एवम् अध्यर्थशब्दस्य संख्यासंज्ञायाः अपरं प्रयोजनं कन्विधिः अध्यर्थकम् इति अध्यर्थेन क्रियतम् इत्यर्थे अध्यर्थशब्दात् संख्याया अतिशदन्तायाः कन् इति सूत्रेण कन् प्रत्यये अध्यर्थकम् इति रूपं भवति संख्याया अतिशदन्तायाः कन् इति सूत्रस्य इदमुदाहरणं पञ्चकः बहुकः इति पञ्चभिः क्रीतः इत्यर्थे कन् प्रत्यये पञ्चकः इति भवति बहुभिः क्रीतः इत्यर्थे बहुकः इति रूपं भवति तत्र पञ्चमशब्दस्य बहुशब्दस्य च संख्यासंज्ञायाः सद्भावात् तत्र कन् सिद्ध्यति तथैव अध्यर्थशब्दस्यापि संख्यासंज्ञायाः सद्भावे एव अध्यर्थशब्दात् संख्याया अतिशदन्तायाः कन् इति सूत्रेण कन् प्रत्ययः सिद्ध्यति अध्यर्थकम् इति रूपं भवति अतः अध्यर्थशब्दात् कन् प्रत्यय सिद्ध्यर्थम् अध्यर्थशब्दस्य अवश्यं संख्यासंज्ञा वक्तव्या इदं भवद्भिः ज्ञातव्यं यदि अध्यर्थशब्दस्य संख्यासंज्ञा न स्यात् तर्हि किं भवति इत्युक्तौ तेन क्रियतम् इति सूत्रेण ठञ् प्रत्ययः भवति आध्यर्थिकम् इति अनिष्टं रूपं स्यात् ततः तन्मा भूत् इत्येवमर्थम् अध्यर्थकम् इति रूपसिद्ध्यर्थं तत्र कन् प्रत्ययसिद्ध्यर्थम् अध्यर्थशब्दस्य संख्यासंज्ञा अवश्यं वक्तव्या एतावत्पर्यन्तम् अध्यर्थशब्दस्य संख्यासंज्ञायाः प्रयोजनम् उक्तम् एकं प्रयोजनं समासविधिः अपरं प्रयोजनं कन्विधिः इति इदानीम् अपरं प्रयोजनम् उच्यते लुकिचाग्रहणम् इति अध्यर्थपूर्वद्विगोर्लुगसंज्ञायाम् इति सूत्रेण तत्र अध्यर्थपूर्वात् द्विगोश्च परस्य तद्धितस्य लुक् विधीयते इदानीं यदि अध्यर्थशब्दस्य संख्यासंज्ञा स्यात् तर्हि तेन साकं समासः द्विगुसमासः भवति संख्यापूर्वो द्विगुः इति सूत्रात् अतः द्विगोर्लुगसंज्ञायाम् इति न्यासेनैव अलम् तेनैव अध्यर्थपूर्वसमासेपि द्विगुत्वात्
तद्धि तस्य लुक् सम्भवति। अतः अध्यर्थेन शूर्पेण क्रीतमित्यर्थे अध्यर्थशूर्पम् इति रूपं सिद्ध्यति। अतः इदम् अपरं प्रयोजनम् अध्यर्थशब्दस्य संख्यासंज्ञायां लुकिचाग्रहणम् इति। अर्धपूर्वपदश्च पूरणप्रत्ययान्तः इति अपरं वार्तिकम्। अयमर्थः यः शब्दः अर्धपूर्वपदः भवति पूरणप्रत्ययान्तश्च भवति तस्यापि शब्दस्य संख्यासंज्ञा वक्तव्या इति। अर्थात् यस्मिन् शब्दे पूर्वपदम् अर्धशब्दः भवति द्वितीयं पदम् उत्तरपदं पूरणप्रत्ययान्तं भवति तत्रापि संख्यासंज्ञा वक्तव्या इति। किं प्रयोजनं? समासकन्विध्यर्थं। समासविधिः प्रयोजनं, कन्विधिः प्रयोजनम्। उदाहरणं पश्यन्तु। समासविधेः अर्थपञ्चमशूर्पम् इति। अर्धपञ्चमशब्दस्य संख्यासंज्ञायाः सद्भावे एव अर्धपञ्चमेन शूर्पेण क्रीतमित्यर्थे तद्धितार्धोत्तरपदसमाहारे च इति सूत्रेण समासः सिद्ध्यति, नो चेत् नैव भविष्यति। अर्धपञ्चमशब्दः कीदृशः इत्युक्तौ पूर्वपदम् अर्धशब्दः, उत्तरपदं पञ्चमशब्दः पूर्णप्रत्ययान्तः। पञ्चमशब्दात् तस्य पूरणे डट् इति सूत्रेण डट् प्रत्यये, नान्ताद् असंख्यादेर्मट् इति सूत्रेण तस्य मडागमे, नकारलोपे पंचमा इति रूपं पंचमः इति। एवञ्च अर्धपञ्चमशब्दे पूर्वपदम् अर्धपदम् उत्तरपदं पूर्णप्रत्ययान्तम्। अतः अयं शब्दः अर्धपूर्वपदः पूर्णप्रत्ययान्तः। अतश्च अर्धपञ्चमशब्दस्य अनेन वार्तिकेन संख्यासंज्ञायां सिद्धायाम् अर्धपञ्चमेन शूर्पेण क्रीतमित्यर्थे तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासे प्रातिपदिकसंज्ञायां सुब्लुकि अर्धपञ्चमा इति जाते शूर्पात् ऐ अन्यतरस्याम् इति सूत्रेण विकल्पेन ऐ प्रत्यये तदभावे ठञ् वा कृते उभयोः अध्यर्थपूर्व द्विगोर्लुगसंज्ञायामिति सूत्रेण लुकि अर्धपञ्चमशूर्पमिति रूपं भवति। इदं पश्यन्तु। संख्यावाचकेन अस्माभिः समासः कृतः, अतः अयं समासः द्विगुसमासः भवति। अतः अध्यर्थपूर्वद्विगोर्लुगसंज्ञायामिति सूत्रेण तद्धितस्य लुक् भवति। एवं अर्धपूर्वपदस्य पूर्णप्रत्ययान्तस्य च संख्यासंज्ञायाम् अपरं प्रयोजनं कन्विधिः। अर्धपञ्चमकम् इति। अर्धपञ्चमेन क्रीतमित्यर्थे अर्धपञ्चमशब्दात् संख्याया अतिशदन्तायाः कन् इति सूत्रेण कन् प्रत्यये अर्धपञ्चमकम् इति रूपं सिद्ध्यति। अधिकग्रहणञ्चालुकि समासोत्तरपदवृद्ध्यर्थम् इति अपरं वार्तिकम्। अधिकग्रहणञ्च संख्यासंज्ञायां कर्तव्यम्। अर्थात् बहुगणवतुडति संख्या इति संख्यासंज्ञासूत्रे अधिकशब्दमपि संयोज्य अधिकशब्दस्यापि संख्यासंज्ञा वक्तव्या। किं प्रयोजनं? समासोत्तरपदवृद्ध्यर्थम्। समासः प्रयोजनम्, उत्तरपदवृद्धिश्च प्रयोजनम्। परन्तु इयं संख्यासंज्ञा अलुक्येव। लुग् विषये तु अध्यर्थपूर्वद्विगोर्लुगसंज्ञायामिति लुग् विषये तु इयं संख्यासंज्ञा न प्रवर्तते। तत्र उदाहरणं मया प्रदर्श्यते। अधिकषाष्टिकः, अधिकसाप्ततिकः इति। अधिकया षष्ट्या क्रीतः इत्यर्थे अधिकशब्दस्य यदि
संख्यासंज्ञा स्यात् तदानीमेव तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासो भवति। समासानन्तरं प्रातिपदिकसंज्ञायां सुब्लुकि तत्र तद्धितकार्यादिषु कृतेषु अधिकशाष्टिकः इति रूपं भवति। एवम् अधिकया सप्तत्या क्रियतः इत्यर्थे अधिकशब्दस्य संख्यासंज्ञायाः सद्भावे एव तद्धितार्थोत्तरपदसमाहारे च इति सूत्रेण समासः सिद्ध्यति। समासानन्तरं प्रातिपदिकसंज्ञायां सुब्लुकि अधिकसप्तति इति जाते तेन क्रियतमिति सूत्रेण ठञ् प्रत्यये अधिकसाप्ततिकः इति रूपं भवति। एवम् अधिकपदस्य संख्यासंज्ञायाः इदम् अपरं प्रयोजनम् उत्तरपदवृद्धिः। अधिकशाष्टिकः अधिकसाप्ततिकः इति। अधिकया षष्ट्या क्रियतः अधिकया सप्तत्या क्रियतः इत्यर्थे समासे तेन क्रियतमिति ठञ् संख्यायाः संवत्सरसंख्यस्य च इति सूत्रेण उत्तरपदवृद्धिः भवति। अधिकशाष्टिकः अधिकसाप्ततिकः इति रूपे भवतः। अस्मिन् सूत्रे अलुकि इत्युक्तं लुग् विषये तु इयं संख्यासंज्ञा न प्रवर्तते इति। अत एव अधिकया षष्ट्या क्रियतः अधिकया सप्तत्या क्रियतः इत्यर्थे समासे अध्यर्थपूर्वद्विगोर्लुकसंज्ञायामिति तथितस्य लुक् प्राप्तः। परन्तु लुग् विषये तत्र अधिकशब्दस्य संख्यासंज्ञा नास्ति इति कृत्वा अध्यर्थपूर्वद्विगोर्लुकसंज्ञायामिति सूत्रेण तथितप्रत्ययस्य लुक् न जातः। अधिकशाष्टिकः अधिकसाप्ततिकः इति रूपे भवतः। अधिकशब्दस्य संख्यासंज्ञायाम् अपरं प्रयोजनमुच्यते बहुव्रीहौ च ग्रहणम् इति वार्तिकेन। बहुव्रीहौ च अधिकशब्दस्य ग्रहणं नावश्यकं न कर्तव्यम् इत्यर्थः। संख्यया अव्यया सन्नादूराधिकसंख्या संख्येये इति सूत्रेण बहुव्रीहि समासः। उपदशाः इत्युदाहरणम्। इदानीं चत्वारिंशतः अधिकाः अधिकचत्वारिंशाः इति प्रयोगः। तत्र चत्वारिंशत् इति संख्यावाचकम्। तेन सह अधिकशब्देन अनेन सूत्रेण बहुव्रीहि समासः भवति। संख्यया अव्यया सन्नादूराधिकसंख्याः संख्येये इति सूत्रेण। यदि अधिकशब्दस्य संख्यासंज्ञा स्यात् अधिकशब्दस्य समासादिसिद्धिरेव न प्रयोजनं किन्तु लाघवमपि वर्तते। अत्र चत्वारिंशतः अधिकाः इत्यत्र बहुव्रीहि समासानन्तरं बहुव्रीहौ संख्येये डजबहुगणाति सूत्रेण डच् प्रत्यये अधिकचत्वारिंशत् आ इति जाते टेः इति सूत्रेण टिलोपे अधिकचत्वारिंशा इति जाते सुबादिकार्ये कृते अधिकचत्वारिंशाः इति रूपं भवति। महाभाष्ये अन्ते इदं सूत्रं प्रत्याख्यातं बह्वादीनामग्रहणम् इति वार्तिकेन। बह्वादीनां संख्यासंज्ञा नैव वक्तव्या इति इदं सूत्रं प्रत्याख्यातुं शक्यते इति। अयि भोः, बह्वादीनां यदि संख्यासंज्ञा न विधीयते तर्हि संख्याप्रदेशेषु संख्याया अतिशदन्तायाः कनु
इत्यादि सूत्रेषु कथं बह्वादीनां संख्यासंप्रत्ययः भवेत् इत्युक्तौ ज्ञापकात् सिद्धं वतोरिड्वा इत्युक्तं भाष्ये। बह्वादीनामपि संख्यासंज्ञा भवति इति ज्ञापकात् सिद्ध्यति इत्युच्यते। कथं? वतोरिड्वा इति सूत्रं। वत्वन्तात् कनः इड्वा स्यात् इति सूत्रार्थः। तावति कः तावत् कः इति रूपद्वयं भवति। तावता क्रीतः इत्यर्थे यत्तदेतेभ्यः परिमाणे वतुपु इति सूत्रेण प्रथमतः वतु प्रत्यये तावत् इति जाते कथं भवति? तद् शब्दात् वतु प्रत्यये तद् वत् इति स्थिते आ सर्वनाम्नः इति सूत्रेण दकारस्य आकारे अकस्सवर्णे दीर्घः इति सूत्रेण सवर्णदीर्घे तावत् इति जाते। इदानीं वत्वन्तात् तावत् शब्दात् संख्यावाचकात् इत्यपि मन्तव्यं। संख्याया अतिशदन्तायाः कनु इति सूत्रेण कन् प्रत्यये तावत् कः इति रूपं भवति। तत्र तावत् का इति स्थिते इदानीं वतोरिड्वा इति सूत्रेण वत्वन्तात् परस्य कनः विकल्पेन इडागमे सति तावति कः इति रूपं भवति। इडागमाभावे तावत् कः इति रूपं भवति। अत्र इदं पश्यन्तु। वत्वन्तात् कन् प्रत्ययस्य इडागम विकल्पः विहितः वतोरिड्वा इति सूत्रेण। यदि वत्वन्तस्य संख्यासंज्ञा न स्यात् तर्हि वत्वन्तात् संख्याया अतिशदन्तायाः कन् इति कन् प्रत्यये एव नोत्पद्यते। तर्हि वत्वन्तात् परः कन् प्रत्यये एव नास्ति। तर्हि वत्वन्तात् परस्य कनः इडागमविकल्पः कथं विधातुं शक्यते? वत्वन्तस्य संख्यासंज्ञायां सत्यामेव किल संख्याया अतिशदन्तायाः कन् इति कन् प्रत्ययः सिद्ध्यति। अतः वतोरिड्वा इति वत्वन्तात् कनः इडागम विकल्प विधानात् सामर्थ्यात् वत्वन्तस्य संख्यासंज्ञा भवति इति ज्ञायते। यदि वत्वन्तस्य संख्यासंज्ञाया अभावे वत्वन्तात् कन एव अभावे इड् विधानं व्यर्थमेव स्यात्। वत्वन्तस्य संख्यासंज्ञायां ज्ञापितायां वत्वन्तात् कन् प्रत्यय उत्पत्तेः तस्य वतोरिड्वा इति सूत्रेण विकल्पेन इड्विधानं चरितार्थं भवति। अयुभोः सत्यं वतोरिड्वा इति ज्ञापकात् वत्वन्तस्य संख्यासंज्ञा सिद्ध्यतु। अन्येषां बह्वादीनां संख्यासंज्ञा कथं सिद्ध्यति? वतोरेव तज्ज्ञापकं भवितुमर्हति किल इत्युक्तौ भाष्ये एवम् उक्तं न योगापेक्षं ज्ञापकम् इति। भोः अनेन ज्ञापकेन बह्वादीनामपि संख्यासंज्ञा भवति इति ज्ञायते। सामान्यापेक्षं ज्ञापकम् असति बाधके सामान्यापेक्षं ज्ञापकं भवितुमर्हति इति कृत्वा वतोरिड्वा इति सूत्रेण वत्वन्तात् कनः विकल्पेन इड्विधानं बह्वादीनां शास्त्रसम्मतानां सर्वेषामपि संख्यासंज्ञा सिद्ध्यति इति सिद्धम्। अतः बहुगणवतुडति संख्या इति इदं सूत्रं नावश्यकं। संख्याप्रदेशेषु संख्याया अतिशदन्तायाः कनु इत्यादि संख्याप्रदेशेषु एकादीनामपि ग्रहणं भवति, ज्ञापकसिद्धानां बह्वादीनामपि ग्रहणं भवति इति न कोऽपि दोषः इति इदं बहुगणवतुडति संख्या इति सूत्रं सम्पूर्णम्।